श्रीसूक्त। हरि ओम हिरण्यवर्ण हरिणीं सुवर्ण रजतस्रजाम चंद्रां हिरण्यमयी लक्ष्मीं जातवेदम आवह ताम आवह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वारथमध्याम् हस्तिनाद प्रबोधिनीं श्रियं देवीमुपहवये श्रीराम देवी जुसताम कासोस्मिता हिरण्यप्राकारान्मार्दां ज्वलन्ती तृप्तां त्रपर्यन्तीं पद्मे स्थितां पद्मवर्णातामिहोपहवये श्रियं चन्द्रां प्रभासां यशसां ज्वलन्तीं श्रियं लोकें देवज्योष्टामुदारां तां पद्मिनीं प्रशरणं प्रपद्मे अलक्ष्मी मे नश्यन्तां त्वावृणे आदित्यवर्णे तपसोधि जातो वनस्पतिस्तव वृक्षोतः बिल्वः तस्यां फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मा देवसखः कीर्तिष्यमनिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिसमृद्धि ददातु मे क्षुप्तिपाशामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धि च सर्वान्यर्नुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करिष्यिनीं ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुर्तिवाचः सत्यं सीमहि पशूनां रूपमन्नस्य मयि श्रीहाश्रयन्तां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीमापः सृजन्तु स्निग्धानि चिक्लितवसमे गृहेणी च देवी मातरं श्रियं वासय मे कुले आद्रयः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदोम आवह आद्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदोम आवह ताम आवह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दास्यो स्वान् विन्देयं पुरुषानहं यः शुचिः प्रयन्तो भूत्वा जुहः दाज्यमन्वहं सूक्तं पञ्चदश च श्रीकामः सततं जपेत फलश्रुति पद्मानने पद्मौरु पद्माक्षि पद्मसंभवे तन्मे भजसि पद्माक्षि येन सौख्यमलभाभ्यहम् अश्वदाये गोदाये धनदाये महाधने धनमे लभतां देवी सर्वकामास्य देहि मे पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षि विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्ममयि सन्निधत्वस्व पुत्रं पौत्रं धनं धान्यं हस्त अश्वादि गवे रथं पजानाम भवासि माता आयुष्यत्वं करोतु मे धनमाग्निरधनं वायुरधनं सूर्यो रधनं वसुः धनमीन्द्रो बृहस्पतिरवरुणं धनमस्तु मे वैनतेय सोमं पिम्बं सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्य न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत सरसिजनिलये सरोजहस्ते धवलतरांशुक गन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञेत्री भुवनभूतिकरि प्रसीद मह्यमः विष्णुपत्नीं क्षमां देवी माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवी नमाम्यच्युतवल्लभां महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्म्यः प्रचोदयात् श्रीवर्चस्वमायुष्यमारोग्यमाविधात शोभमानं महीयते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः इति श्रीसूक्तम्।